मध्यप्रदेश विधानसभा निर्वाचनस्य छत्तीसगढ़ विधानसभा निर्वाचनस्य च द्वितीयचरणसम्बद्धं नामाङ्कनं जायमानम्। राज्यद्वये नामाङ्कनस्य अन्तिमतिथिः अक्टोबर् मासस्य 30 दिनाङ्कः निर्धारितः अस्ति। नवम्बर् मासस्य द्वितीयं दिनाङ्कं यावत् नामाङ्कनप्रक्रियातः नाम्नां निष्कासनं भवितुं शक्यम्। अरब सागरे चक्रवातोत्पत्तिः। चक्रवातस्य नाम तेज इति धृतमस्ति। ऋतुविज्ञान विभागानुसारेण रविवासरतः अर्थात् अद्य प्रभृति एष चक्रवातः तीव्रतरः भवितुम् अर्हति। अक्टोबर् मासस्य 24 दिनाङ्कं यावत् ओमान् यमनदेशयोः तटवर्तिक्षेत्रं सम्प्रविशेत्। अन्ताराष्ट्रियवार्तासु इस्रायेलदेशपक्षतः विज्ञापितं यत् गाजाक्षेत्रे आक्रमणानि तीव्रताम् आप्नुयुः इति। पुनरपि तत्पक्षतः आह्वानं यत् गाजानिवासिनः दक्षिणक्षेत्रम् अचिरात् त्यजन्तु। अद्य मानवीयसाहाय्यस्य द्वितीयः समूहः गाजाक्षेत्रं प्राप्नुयात् इत्यपेक्षा। क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट् परिषदः एकदिवसीय विश्वचषकप्रतियोगितायाः 21 सङ्घट्टे अद्य भारतस्य सामुख्यं न्यूजीलेण्ड् दलविरुद्धम्। हिमाचलप्रदेशस्य धर्मशाला क्रीडाङ्गणे एष सङ्घट्टः क्रीडितः भवेत्। ह्यः श्रीलङ्का दक्षिणाफ्रिका दलाभ्यां विजयः अवाप्तः। अद्य महाष्टमी पर्व आचर्यमाणं। देशे सर्वत्र विशेषतः मन्दिरेषु आस्थायाः श्रद्धायाः च भावाधिक्यम् अनुभूयमानम्। प्रतिष्ठापितेषु मातुः दुर्गायाः लघु लघु मन्दिरेषु जय जयकारः गुञ्जायमानः। अभिवादे, अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। पञ्चराज्येषु विधानसभा निर्वाचनानि आलक्ष्य राजनीतिककार्यकलापाः तीव्रीभूताः। मध्यप्रदेश विधानसभा निर्वाचनार्थं नामाङ्कनप्रक्रिया ह्यः प्रारब्धा। अक्टोबर् मासस्य 30 दिनाङ्कं यावत् तत्र नामाङ्कनपत्राणि पूरयिष्यन्ते। तत्रैव नामाङ्कनप्रत्यावर्तनस्य अन्तिमतिथिः नवम्बर् मासस्य 2 दिनाङ्कः अस्ति। प्रदेशस्य मुख्यनिर्वाचनपदाधिकारी उक्तवान् यत् नामाङ्कनप्रक्रियानुसारेण प्रथमदिवसे शनिवासरे 17 प्रत्याशिनः नामाङ्कनपत्राणि पूरितवन्तः। सम्पूर्णप्रदेशे नवम्बर् मासस्य 17 दिनाङ्के एकस्मिन्नेव चरणे मतदानप्रक्रिया सम्पन्ना भविष्यति। मतगणना तावत् डिसेम्बर् मासस्य 3 दिनाङ्के आचरितं स्यात्। तत्रैव छत्तीसगढ़ विधानसभा निर्वाचनानां द्वितीयचरणाय नामाङ्कनप्रक्रिया प्रचलति। द्वितीयचरणस्य 70 नवम्बर् मासस्य 17 दिनाङ्के मतदानं भवेत्। प्रथमचरणाय आहत्य 94,200 प्रत्याशिनः नामाङ्कनपत्राणि पूरितवन्तः। ह्यः भारतीयान्तरिक्षानुसन्धान संघटनेन गगनयानस्य मानवान्तरिक्षोड्डयनाभियानस्य प्रथमपरीक्षणं विहितम्। चन्द्रयानादित्याभियानयोः अनन्तरं श्रीहरिकोटातः गगनयानस्य परीक्षणवाहनदलस्य साफल्येन परीक्षणं जातम्। ह्यः प्रातः 10 वादने एतत् परीक्षणं जातम्। एवं भारतीयान्तरिक्षानुसन्धान संघटनेन गगनयानाभियानाय मानवरहितोड्डयनपरीक्षणं पूर्णायितम्। यदि अन्तरिक्षयानस्य उपप्रणालीनां चालकदलस्य पलायनप्रणालीनां च अन्वेषणं प्रदर्शनमपि आसीत्। वस्तुतः ह्यः प्रातः पूर्वमेव प्राविधिककारणात् तस्य अभियानस्य परीक्षणवाहनपरं प्रक्षेपणं विलम्बायितम् अभवत्। तथापि शीघ्रमेव तत्र परिष्कारे सति ह्यः एव प्रातः 10 वादने इस्रो इत्येतेन नूतनः इतिहासः सृष्टः। गगनयानस्य मानवान्तरिक्षोड्डयनाभियानस्य प्रथमपरीक्षणं सफलतया अभवत्। एतस्य अभियानस्य मुख्यमुद्देश्यं सुरक्षितावरोहणस्य परीक्षणम् आसीत्। भारतीयान्तरिक्षानुसन्धान संघटनप्रमुखः एस् सोमनाथः सहर्षं गगनयानस्य TVD-1 इत्याख्यस्य अभियानस्य सफलप्रक्षेपणपरां घोषणां विहितवान्। एतेन सफलेन परीक्षणेन भारतं तेषु कतिपयेषु देशेषु अन्यतमं भवेत् ये स्वयमेव चालकदलयुतस्य अन्तरिक्षयानस्य प्रक्षेपणं कर्तुं शक्नुवन्ति। I'm very happy
to announce the successful accomplishment of the TVD1 mission. प्रधानमंत्री नरेंद्र मोदी भारतीय अंतरिक्षानुसंधान संघटनं गगनयानस्य एतदभियानमालक्ष्य अभिनन्दितवान्। प्रधानमंत्री एक्स इत्याख्ये सामाजिकान्तर्जालपटले सन्दिष्टवान्। एषा सफलता अस्मान् भारतस्य प्रथमस्य मानवीयान्तरिक्षकार्यक्रमस्य गगनयानस्य सर्वथा साकारीकरणक्रमे एकं पदं समीपं सन्नयति। भारतीयान्तरिक्षानुसन्धानसंघटनस्य वैज्ञानिकेभ्यः मम शुभकामनाः। केन्द्रीय मंत्रिणा जितेन्द्र सिंहेन इसरो इत्यस्य अर्थात् भारतीयान्तरिक्षानुसन्धानसंघटनस्य गगनयानस्य परीक्षणाभियानस्य सफलतायै समेऽपि वैज्ञानिकाः अभिनन्दिताः। जितेन्द्र सिंहः अवदत् यत् एतया सफलतया सह वयं गगनयानस्य यात्रायाः अन्तिमपदं प्रति प्रथमं सोपानम् अधिरूढाः जाताः इति। इस कामयाबी से गगनयान की यात्रा का जो आखिरी पड़ाव है उसकी तरफ आज हमने पहला कदम उठाया है। The first step in the last leg of journey towards the launch of गगनयान। और आज जो प्रशिक्षण हुआ है ये टेस्ट फ्लाइट, इसके बाद इसकी सफलता के बाद एक श्रृंखलाबद्ध तरीके से इस तरह की फ्लाइट्स की जाएंगी। फिर वो मरहला आएगा कि एक गगनयान लगभग 2025 में हम भेज पाएंगे। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं झटिति एव मिलामः। अर्जुन, एग्जाम्स में you made us really proud। अब आगे क्या सोचा है? पापा, मैंने IIT जाना है और इंजीनियर बनना है। Think IIT, think विद्या मंदिर। पुनरपि स्वागतं वार्ताप्रियाणां समेषाम्। अरबसागरे चक्रवातोत्पत्तिः अनुमीयते। तावत् पूर्वमेव चक्रवातस्य नाम तेज इति धृतमस्ति। ऋतुविज्ञानविभागेन उक्तं यत् रविवासरतः अर्थात् अद्य प्रभृति एष चक्रवातः तीव्रतरः भवितुम् अर्हः। ओमानदेशस्य दक्षिणतटं प्रति समीपस्थं यमनदेशं च प्रति चक्रवातः एषः वर्धेत इति सम्भाव्यते। तावत् भारतेपि मत्स्यजीविनः दक्षिणपश्चिमदिशि अरबसागरं प्रति न गन्तुं परामृष्टाः सन्ति। पाकिस्तानस्य पूर्वप्रधानमन्त्री नवाज शरीफ इत्यसौ 4 वर्षानन्तरं ह्यः स्वदेशं प्रत्यागतवान्। 4 वर्षाणि यावत् विदेशे स्थित्वा शरीफः शनिवासरे अपराह्णे इस्लामाबादनगरं प्राप्तवान्, यत्र तस्य स्वागतार्थं तत्रत्यः पूर्वविधिमन्त्री आजम तरार इत्यसौ PMLN इत्यस्य दलस्य च अनेक नेतारः उपस्थिताः आसन्। ध्यातव्यमस्ति यत् नवाज शरीफ इत्यसौ 18-2000 निर्वाचनार्थं तत्रत्य न्यायालयेन अयोग्यः घोषितः आसीत्। ततः 1 वर्षानन्तरं न्यायालयेन कारागारात् एव तदीयचिकित्सार्थं विदेशयात्रायै अनुमतिः दत्ता। ततः प्रभृति एव असौ निगडनभयात् पाकिस्तानदेशात् बहिः एव आसीत्। अथ साम्प्रतमेव निगडनं तस्य न भवेत् इति न्यायालयादेशं प्राप्य सः पुनः स्वदेशं प्रत्यागतः अस्ति। सप्ताहद्वयस्य प्रतीक्षावधेः अनन्तरं गाज़ाक्षेत्रे मानवीयसहायतापरा आपूर्तिः आरब्धा अस्ति। अन्ततः ह्यः इजिप्टदेशेन सह गाज़ाक्षेत्रस्य रफाह इत्याख्यः पारगमनमार्गः उद्घाटितं गतः। ततः मानवीयसाहाय्याय आवश्यकवस्तुभिः पूरितानि ट्रक्यानानि गाज़ाक्षेत्रगतायां सीमायां प्रवेशोन्मुखानि दृष्टानि। ध्यातव्यमस्ति यत् बुधवासरे संयुक्तराज्यामेरिकीय यस्य राष्ट्रपतेः जो बाइडेन इत्यस्य इजिप्टदेशस्य समकक्षस्य अब्दुल फताह अल सीसी इत्यस्य च मध्ये दूरभाषेण वार्तालापः जातः। ततः रफाह पारगमनमार्गस्य उद्घाटनसम्बद्धे विषये सहमतिः अपि जाता। रफाह इत्यतः अवाप्तेषु चित्रेषु संयुक्तराष्ट्रस्य वाहनानि श्वेतध्वजैः सह गाज़ाक्षेत्रं प्रति बहुधा प्रवेशपराणि आलक्षितानि। ध्यातव्यमस्ति यत् हमास इत्यातङ्किसङ्घटनेन बन्धकरूपेण गृहीतयोः संयुक्तराज्यामेरिकादेशस्य महिलयोः मुक्तेः कतिपयहोराभ्यन्तरे रफाह इत्यस्य पारगमनमार्गस्य उद्घाटनमपि जातम्। इजिप्ट संयुक्तराज्यामेरिकादेशयोः सहमत्यानुसारेण इतः केवलं 20 संख्याकानि एव ट्रक्यानानि अनुमतानि, यानि तत्र प्राप्तानि अपि। अपरत्र अन्ताराष्ट्रियमानवसहायकसंस्थाः वदन्ति यत् गाज़ाक्षेत्रस्य स्थितिं विचार्य
बह्वधिकमानवीयसहायतायाः वस्तुतः आवश्यकता अस्ति इति। बल्गारिया देशस्य राजधान्यां सोफिया इत्यत्र सोफिया विश्वविद्यालयेन भारतीयाध्ययनस्य स्थापनायाः 40 वर्षपूर्त्यवसरः आचरितः। अस्मिन् अवसरे त्रिदिनात्मकप्राच्यविद्यापरं सम्मेलनम् आयोजितं गतं, यत्र नॉर्वे, पोलेण्ड्, क्रोएशिया, ब्रिटेन्, हंगरी, भारत, बुल्गारिया देशानां प्रायः 40 विद्वद्भिः शोधपत्राणि प्रस्तुतानि। समापनसत्रे 3 विद्वांसः सार्वजनिकव्याख्यानाय आमन्त्रिताः आसन्, यस्मिन् बल्गेरिया देशस्य प्राच्यविद्रूपेण ख्याता सोफिया विश्वविद्यालयस्य प्रोफेसर् मिलिना ब्रातोयेवा स्वीय व्याख्यानं दत्तवती। नॉर्वे देशस्य प्रोफेसर् नुट् जैकब्सन्, हंगरी देशस्य प्रोफेसर् लास्लो फोरिज् इत्येते शोधपत्राणि प्रस्तुतवन्तः, सार्वजनिकव्याख्यानं च दत्तवन्तः। प्रोफेसर् चन्द्रभूषण झा सार्वजनिकव्याख्यानाय विशेषातिथिरूपेण तत्र आमन्त्रितः आसीत्। बल्गारिया देशे भारतीयराजदूतः श्री संजय राणा इत्यसौ अपि सम्मेलनं सम्बोधितवान्। भारत बोध श्रृंखलायां भारतीय ज्ञान परंपरा विषयकः कार्यक्रमः ह्यः समाप्तिं गतः। CPDHE इत्येतद्वारा 6 दिवसीय लघुप्रशिक्षणकार्यक्रमः अक्टोबर् मासस्य 16 दिनाङ्के आरब्धः अथ ह्यः 21 दिनाङ्के समाप्तिं गतः। अस्य कार्यक्रमस्य समापनसत्रं दिल्लीस्थिते CPDHE इत्यत्र अभवत्। अस्मिन् कार्यक्रमे भारतस्य विभिन्नतायाम् एकता प्रदर्शनपराणां कलानां प्रस्तुतिः अवलोकितं गता। विशिष्टातिथिरूपेण केरलराज्यस्य राज्यपालः मोहम्मद आरिफ खान इत्यसौ कार्यक्रमं सम्बोधितवान्। अस्मिन् कार्यक्रमे विश्वविद्यालयानुदानायोगस्य सचिवः प्रोफेसर् मनीष जोशी अपि उपस्थितः आसीत्। तेन उक्तं यत् भारतीयज्ञानपरम्परा वैज्ञानिकी अस्ति, अस्याः उपयोगः भविष्यस्य समस्या समाधानार्थं भवेत्। कार्यक्रमे विशिष्टातिथिः प्रख्यातविचारकः इन्द्रेशकुमारः उक्तवान् यत् शिक्षा अस्माकं बहिर्भूतं विकासं करोति, तत्रैव ज्ञानं जीवनमूल्यं शिक्षयति, अथ अस्माकम् आन्तरिकविकासं च करोति इति। अन्ताराष्ट्रीय क्रिकेट परिषदः एकदिवसीय विश्वचषक प्रतियोगितायाः एकविंशे संघट्टे अद्य भारतस्य सामुख्यं न्यूजीलैण्ड् दलविरुद्धं भवेत्। हिमाचलप्रदेशस्य धर्मशाला क्रीडाङ्गणे एष संघट्टः क्रीडितः भवेत्। दलद्वयमेव स्वस्वचतुर्षु संघट्टेषु विजयं प्राप्य अङ्कतालिकायां प्रथमे द्वितीये च स्थानयोः राजमानम् अस्ति। विश्वचषकप्रतियोगिते इतिहासे तावत् दलद्वयमध्ये रोमाञ्चपूर्णाः क्रीडाः जाताः सन्ति इति ध्यात्वा अद्य अपि क्रिकेट् प्रेमिभिः रोमाञ्चपूर्णः संघट्टः अनुमीयते। प्रिय वीक्षकाः, वार्तावली कार्यक्रमस्य पुनः प्रसारणं सद्यः एव प्रातः 7:30 भविष्यति। या देवी सर्वभूतेषु मातृरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। सहयज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्टकामदो। सिन्दूरारुण विग्रहां त्रिनयनां माणिक्यमौली स्फुरत् तारानायक शेखरां स्मितमुखीमापीनवक्षोरुहा। फोटो देख रहे हैं, मैं वो कोई फैक्ट चेक करना चाहता है कि राज्य